सर्वेषां नमस्कारः। प्रार्थनया आरम्भं कुर्मः। ॐ तत्तु भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। मंत्रार्थ चिंतन वर्गः प्रवर्तमानः अस्ति। तत्र वयं मंत्रान् पंचसंख्याकान् मंत्रान् चिन्तितवन्तः। मंत्रान् तेषां अर्थं च वयं चिन्तितवन्तः। गतपर्याये शान्तिमन्त्र पृथिवी शान्ता साग्निना शान्ता सामे शान्ता शुचं शमयतु इत्येनं मन्त्रं तदर्थं च चिन्तितवन्तः। अस्मिन् इदानीं षष्ठः मन्त्रः अस्माभिः आरब्धव्यः अस्ति। अत्र असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय इत्ययं मन्त्रः। ओम शान्तिः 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 इत्ययं मन्त्रः स्वीकर्तव्यः अस्ति। अयं च मन्त्रः बृहदारण्यकोपनिषदि वर्तते। तस्य रेफरेन्स् अपि दत्तमस्ति 1.3.28 इति। सो तादृशः अयं वैदिकः एव मन्त्रः असतो मा सद्गमय इति। तस्य उपनिषद अन्तर्गतत्वात् उपनिषदि अयं मन्त्रः वर्तते इति कृत्वा तत्र आचार्याणां शङ्करभगवत्पादानां भाष्यमनुसृत्य वयं तदर्थचिन्तनं कुर्मः। तत्र एवमस्ति। सामान्य अर्थः कः भवति? असत् अनरियल, सत् रियल। सो असत्तः सत् गमयतु। सो फ्रॉम अनरियल टू रियल गच्छामः। तमसः ज्योतिर्गमय, तमः अंधकारः डार्कनेस, ज्योतिः लाइट। सो फ्रॉम डार्कनेस टू लाइट facilitate us to move from darkness to light iti prarthana. मृत्योर्मा अमृतं गमय, मरणात् अमरण धर्मत्वं यथा वयं प्राप्नुयाम तथा कारयतु इति सामान्यः अर्थः भवति। भाष्यगतः अर्थः कः इति सान्दर्भिकः भाष्यगतः सांप्रदायिकः पारंपरिकः अर्थः कः इति वयं भाष्यावलोकनेन ज्ञातुं प्रभवामः। असत् स्वाभाविक कर्म विज्ञाने इति वदति आचार्यः शङ्करः। असत् शब्दस्य स्वाभाविक कर्म विज्ञाने इति विवरणं करोति। स्वाभाविक नाम यत् स्वभावतः केनापि बोधनीयं नास्ति। अस्माकं स्वभावः सत्त्वरजस्तमो गुणात्मकः। तदनुगुणं यद्वयं कर्म कुर्मः। विज्ञानं नाम अनुभवात्मकं ज्ञानं। सो यत् कर्म स्वभावतः सिद्ध्यति। रात्रिकालः आगतः चेत् निद्रा करणीया। स्वयं निद्रा अस्मान् आवृणोति। तत् स्वाभाविकं कर्म। प्रातः सूर्योदये जाते जागरणीयं। जागृतिः स्वयमपि भवति कदाचित् बहुना। दन्तधावनं, स्नानं, भोजनं, कार्यालयगमनम् इत्यादि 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 निरन्तरकार्याणि एतत् सर्वं स्वाभाविकं कर्म। स्वाभाविकं कर्म कुर्वाणाः वयं स्वाभाविककर्मजनितविज्ञानमपि प्राप्नुयाम। विज्ञानं नाम अनुभवात्मकं ज्ञानं। तर्हि कदा इदानीं तस्य अनुभवः नाम अनुभवजनितं ज्ञानम्। अग्निः, अग्निः नाम तत्र उष्णः, हस्तः न स्थापनीयः, हस्तं दहति इत्यादि। जलं शीतं
यदि शरीरे तत्र दाहः भवति किञ्चिदिव जलं पीयते चेत् पिपासा भवति चेत् तत्र जलस्य शमनं भवति तत्र पिपासायाः शमनं भवति इति अनुभवात्मकं ज्ञानम् अनुभवतः कृतवन्तः पूर्वम् अनुभूतं तद् अनुभवतः अस्माभिः तत् प्राप्यते तद् अनुभवात्मकं ज्ञानम् एतत् सर्वमपि स्वाभाविकम् स्वयं कर्म कुर्वाणाः हैंड्स ऑन एक्सपीरियंस यत् प्राप्नुमः तत् विज्ञानं स्वाभाविकं विज्ञानं केनापि वक्तव्यं नास्ति स्वयमेव तस्य किं बै एक्सपीरियंस स्वयं स्वाभाविक अनुभवः तत् स्वाभाविक कर्म विज्ञाने तत् असत् इति उच्यते सत् तर्हि किं वास्तविकं किं शास्त्रीय कर्म विज्ञाने शास्त्रे यत् कर्म उक्तमस्ति शास्त्रे यद् अनुभवात्मकं ज्ञानं संविभक्तमस्ति तत् सत् इति उच्यते असत् नाम यत् नाम सामान्यतः शास्त्रे अपि सत् असतोः निर्णयः कथं क्रियते सोत्तरकाल ज्ञानबाध्यत्वं यत् कालांतरे बाधितं भवति यत् कालांतरे नेगेटेड भवति तद् असत् इति उच्यते यत् निरन्तरम् अनुवर्तते दैट व्हिच विल नॉट बी नेगेटेड सो तत् सत् इति उच्यते शास्त्रे यदुक्तमस्ति कर्म च विज्ञानं च तत् सत् यतोहि तत् सार्वकालिकं नाम इट इज रेलेवेंट अक्रॉस टाइम्स इत्यतः अतः यत् रेलेवेंट अक्रॉस टाइम्स एंड अन्यत् यच्च धर्मार्थ काम मोक्ष रूप पुरुषार्थं प्रति नयति तदेव खलु शास्त्रे अपि उक्तम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ धर्माधारिततया अर्थ संपादनं धर्माधारिततया कामोपभोगः मोक्षार्थं यत्नः एतद्विषये यत् शास्त्रे कर्म उक्तं यच्च अनुभवात्मकं ज्ञानं संविभक्तं तत् सत् इति उच्यते अन्यत् केवलम् अर्थः केवलं कामः तदर्थं यः प्रयत्नः तत् स्वाभाविकमेव भवति स्वाभाविक स्वाभाविक क्रियाकलापैः अस्माकं बहुधा खेदः भवति यतोहि तत् तत् वयं तदेव पारमार्थिकम् इति चिन्तयन्तः प्रवर्तामहे किन्तु तत्र पुनः अन्ते जनाः ततः किं ततः किं ततः किं ततः किम् इति मार्गं प्रति आगच्छन्ति तत्र किमस्ति तत्र किमस्ति तत्र किमस्ति किमपि नास्ति इति डिसिल्यूशन्मेंट अनुभूयते तदेव सर्वम् इति भावयन्तः गच्छन्ति जनाः अहमिकया इंजीनियरिंग अनन्तरं मेडिकल प्रोफेशन कंप्यूटर इत्यादि एआई इत्यादि इत्यादि बहु न कर्तव्यम् इति न तदेव सर्वं तदेव सत् तदेव पारमार्थिकम् इति चिन्तयन्तः अहमिकया तत्र जनाः गच्छन्ति परन्तु किंचित् दूरं गत्वा अवगच्छन्ति ओ अत्र किमपि नास्ति खलु अत्र वास्तविकं किंचित् नास्ति मनसः शान्तिदायकं किंचित् नास्ति मनसः उद्वेजकतया एव एतत् सर्वम् अस्ति इति भावः उदेति अतः तत्र तदीयं यत् सौन्दर्यं दूरात् अनुभूतं तत् समीपं गच्छामः चेत् तत्र किमपि नास्ति इति तदेव असत् इति उच्यते मिराज मृगमरीचिका अपि खलु दूरात् जलमस्तीव भाति धावामः तत्प्रति यदा निकटं प्राप्नुमः तत्र वस्तुतः जलं नास्ति इति तत् असत् इति उच्यते प्रतिभाति तत्र प्रतिभानं तत्र सौन्दर्यं तदस्ति परन्तु निकटं गम्यते चेत् तत् किमपि नास्ति परन्तु एतत् स्वाभाविक ज्ञानतः एतत् सर्वं दूरात् अहमपि पश्यामि मम स्वभावतः अहं पश्यामि मम नेत्रे स्तः
अहं पश्यामि तत्र जलमस्ति इव भाति, परन्तु शास्त्रं वदति किञ्चित् विवेचनं करोतु, विचिन्त्य विवेकपुरस्सरं तत् अस्माकं प्राचीनानां बहु बहु बहुशतमानानाम् अनुभवः आगमरूपेण शास्त्ररूपेण कृतः वर्तते। तत् शास्त्रीयं कर्म, नित्यकर्म, नैमित्तिककर्म, काम्यकर्म, निषिद्धकर्म इत्येवम् उक्तमस्ति। किं किं नित्यकर्म कर्तव्यं? प्रातः सन्ध्यावन्दनम्, अनन्तरम् अग्निकार्यं, ब्रह्मयज्ञः, विवाहे चाते सति औपासनम्, अग्निहोत्रम् इति समीचीनव्यवस्था अस्ति। एवं नित्यकर्म व्यवस्था अस्ति। पुनः आयुर्वेदशास्त्रं प्रति गच्छन्ति चेत् प्रातः कदा उत्थातव्यं? ब्राह्मे मुहूर्ते उत्तिष्ठेत्, स्वस्थो रक्षार्थमायुषः इत्यतः आरभ्य प्रातः उत्थानादारभ्य कदा शयनं कर्तव्यं, रात्रौ कीदृशं भोजनं करणीयं, नासिकायाः शुद्धिः कथं करणीया, नेत्रयोः शुद्धिः कथं करणीया, मुखस्य शुद्धिः कथं करणीया, कर्णशुद्धिः कथं करणीया, समग्रशरीरस्य शौचं कथम् आपादनीयम् इति मैन्यूट् डीटेल्स्, तत्सर्वं शास्त्रीयं कर्म। शास्त्रे यदुक्तं कर्म तत् शास्त्रीयं कर्म। तदनन्तरं विज्ञानमपि अस्ति। विज्ञानम् इति चेत् तज्जनित अनुभवः अपि संविभज्यते। रामायण महाभारतादिषु कथारूपेण प्राचीनानाम् अनुभवः संविभज्यते। कृष्णः अपि वदति ज्ञानं विज्ञानसहितं यज्ञात्वा मृतमश्नुते इति। ज्ञानं सम्पादयतु, ज्येष्ठानां यद् अनुभवात्मकं ज्ञानमस्ति, विशिष्य तत्र इतिहासपुराणाभ्यां वेदं समुपबृंहयेत्, बिभेत्यल्पश्रुताद्वेदः मामयं प्रहरिष्यति इति। वेदे यत् कर्म विहितं तत् किमर्थं कर्तव्यं, कथं कर्तव्यं, के कृतवन्तः, किं प्राप्तवन्तः, तेषाम् अनुभवः कः इत्यादि सर्वमपि यत्र संकलितं भवति तत् विज्ञानम् इत्युच्यते। तदपि विज्ञानम् इतिहासपुराणात्मना संकलितम्। इदानीं धर्ममार्गे गन्तव्यम्, अधर्मः त्यक्तव्यः। तर्हि धर्ममार्गे किमर्थं गन्तव्यं, कथं गन्तव्यं, तस्य सूक्ष्मताः काः सन्ति इत्यादि सर्वं रामायण महाभारतादि कथासु निरूपिताः सन्ति। अधर्मे गम्यते चेत् किं भवति इत्यपि तत्सर्वं तदनुभवात्मकतया महाभारतं द्रष्टव्यं। नाना कथाः उपकथाः तत्सर्वं तत्र अनुभवात्मकं ज्ञानम्। अन्यत् आचार्याः ये तत् पाठयन्ति, बोधकाः शास्त्रीयशैल्या, तेषां सकाशादपि विज्ञानं प्राप्तुं शक्यते, अनुभवात्मकं ज्ञानं प्राप्तुं शक्यते। तस्मात् स्वीय बुद्ध्या यत् कर्म क्रियते, स्वीय अनुभवेन यत् क्रियते तदस्ति, परन्तु तद् रॉ मेटीरियल् अस्ति। तत् शास्त्रीयकर्मणा परिष्कर्तव्यम्। जीवने कर्म विज्ञानं च सर्वथा अपेक्षितम्। अतएव उच्यते अत्र कस्य तिरस्कारः नास्ति। अत्र कामन् टर्म् किमस्ति इति चेत् कर्म विज्ञानम् इति। अत्रापि सत् असत् मध्ये अपि कर्म विज्ञानम् अस्ति, सद् मध्ये अपि कर्म विज्ञानम् अस्ति। सो कामन् टर्म् अत्र अनुवर्ति पदं कर्म विज्ञानञ्च। तर्हि जीवनं यदि सम्यक् कर्तव्यं, सम्यक् निर्वोढव्यं, तर्हि कर्म कर्तव्यमेव। तत्र उपायान्तरं नास्ति। न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत् इति स्वयं भगवान् कृष्णः वदति। कर्मणः धावनम् उपायः नास्ति। कर्म कर्तव्यमेव, परन्तु कीदृशं कर्म कर्तव्यं? स्वस्य रागद्वेष कामक्रोधादि प्रेरित कर्म करणापेक्षया
शास्त्रे यदुक्तमस्ति तादृशं कर्म कर्तव्यम्। बहुविध उपायाः शास्त्रे उच्यन्ते। कथं जीवनं कर्तव्यं, तत्र दैवी सम्पत् इति उच्यते, आसुरी सम्पत् इति उच्यते। दैवी सम्पत् भरितत्वेन अस्माभिः भवितव्यम् अभयं, सत्त्वसंशुद्धिः, ज्ञानयोगव्यवस्थितिः, दानं, दमः, यज्ञः, स्वाध्यायः, तपः, आर्जवम् इति विशालमस्ति शास्त्रम्। स्वयं कृष्णः अपि वदति तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति। तर्हि शास्त्रे यत् कर्म उक्तं तत् कर्म कर्तव्यं। जनाः पृच्छन्ति, स्वयं संस्कृतक्षेत्रे संस्कृते अपि श्लोकाः सन्ति। अनन्तशास्त्रं बहुवेदितव्यम्, अल्पश्च कालः बहवश्च विघ्नाः इति। बहूनि शास्त्राणि सन्ति खलु भो, किं शास्त्रम् अनुसर्तव्यम् इति यदा प्रश्नः भवति, तत्रापि किमस्ति, श्रुतयश्च भिन्नाः स्मृतयश्च भिन्नाः नैको ऋषिः यस्य मतं प्रमाणं धर्मस्य तत्त्वं निहितं गुहायां महाजनो येन गतः सपन्थाः इति। नाम स्वस्य कुलाचार, महाजन शब्दस्य नाना अर्थाः वक्तुं शक्यन्ते। किं कर्तव्यं, कुतः आरम्भः करणीयः, कुतः अस्माभिः एतावत् पर्यन्तं धार्मिकं जीवनं कृतं, कुलपरम्परातः। अस्माकं कुलपरम्परातः अस्माकं पिता पितामहः प्रपितामहः येन मार्गेण शास्त्रीयं जीवनं यापितवन्तः तेन मार्गेण गम्यताम्। That's the most tangible and easy way to identify what is अहं पुस्तकानि पठितुं न शक्नोमि, धर्मशास्त्रं पठितुं न शक्नोमि। तर्हि मम पूर्वजाः अस्मिन् सनातनधर्मे कथं जीवितवन्तः, तेषां के व्यवहाराः आसन्, अस्माकं कुलदेवता का, अस्माकं गृहदेवता का, एकैकस्मिन्नपि अनुष्ठाने पूर्वजाः कथं कृतवन्तः, तदनुसृत्य वयं कार्यम् आरभामहे चेदपि अलं। ततः आरम्भः। यथा यथा कुर्वन्तः भवामः जिज्ञासा वर्धते, यथा यथा जिज्ञासा वर्धते तथा कथं करणीयम् इतोपि हाउ टू रिफाइन इट फर्दर इति यदा भवति तदा परितः विद्वांसः भवन्ति, तान् उपसृत्य तेषां निकटं गत्वा अवगन्तुं शक्नुमः। तर्हि हाउ टू स्टार्ट शास्त्रीयं कर्म, स्वपिता स्वपितामहः स्वप्रपितामहः यद्यत् कृतवान् तत् कर्तव्यं, तेन स्वयं शास्त्रीयं कर्म गिव्स राइज टू शास्त्रीयं विज्ञानम्, स्वाभाविकं कर्म गिव्स राइज टू स्वाभाविकं विज्ञानम्। एक्सपीरियंशियल नॉलेज यत् करोति तस्यैव खलु अनुभवः जायते। एवमेव शास्त्रीयं कर्म कुरु, किञ्चित् अध्ययनमपि करणीयम्। भगवद्गीतातः आरम्भं कुर्मः। भगवद्गीतायाः अध्ययनं जीवने किञ्चित् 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 पठनं, प्रातः प्रातः किञ्चित् उत्थाय कर्मयोगः, भक्तियोगः, ज्ञानयोगः, राजयोगः, 18 अध्यायाः सन्ति। जीवनाय एकः ग्रन्थः अलम्। तस्मात् ततः अपि शास्त्रीयं कर्म किं, शास्त्रीयं विज्ञानं किम् इति तस्य अध्ययनं ततः आरम्भः कर्तुं शक्यते। वेरी सिंपल स्टार्ट कर्तुं शक्यते। क्रमेण तदेव बीजं यदा उप्यते क्रमेण तद्वर्धते। तस्मात् शास्त्रीय कर्म, स्वाभाविक कर्म विज्ञानतः शास्त्रीय कर्म विज्ञानं प्रति ट्रांसिशनिंग कथम् इति चेत् स्वकुलाचारस्य तत्रापि किञ्चित् विवेकः कर्तव्यः। नाम पुराणमित्येव न साधु सर्वं न चापि काव्यं नवमित्यवद्यं सन्तः परीक्षान्यतरद्भजन्ते मूढः परप्रत्ययने बुद्धिः इति। तर्हि पूर्वजाः यद्यद् कृतवन्तः, यद्यद् यथा यथा कृतवन्तः तथा तथा एव कर्तव्यम् इति नास्ति। मम पूर्वजानां समीपे द्विचक्रिका न आसीत्, बैक् न आसीत्, अतः पद्भ्यां गमनागमनं कुर्वन्ति स्म। तर्हि मयापि तदेव कर्तव्यम्।
तथा न किंचित विवेचनं किंचित विवेकः परिवर्तित परिस्थिति अनुसारं वितौट लूजिंग द स्पिरिट ऑफ व्हाट दे डिड अतएव खलु वयं मानवाः विवेकवन्तः तर्हि अस्माकं विवेकपूर्णतया पूर्वजानां जीवनम् अनुसरन्तः तेषां कर्म वयं पालयामः ततः क्रमेण जिज्ञासा वर्धते अनुभवः वर्धते विज्ञानम् अपि प्राप्यते तेन सह गीतायाः अध्ययनमपि यदा योजयामः क्रमेण स्वाभाविक विज्ञानतः कर्म विज्ञानतः शास्त्रीय कर्म विज्ञानं प्रति ट्रान्सिशनिंग कर्तुं शक्यते पश्यन्तु वेदस्य इदं महत्त्वं तत् असतः सत् गच्छन्तु इति ज्ञापयति वेदः सर्वविध चिन्तनमपि तत्र वेदे एव अस्ति जनाः असन्मार्गे सञ्चरन्तः भवन्ति ते सन्मार्गं प्रति प्रेरणीयाः इति स्वयं विचिन्त्य वेदः ततः एव शान्तिः लभ्यते पश्यन्तु अयं शान्तिमन्त्रः असन्मार्गात् सन्मार्गगमनं किमर्थम् इति चेत् शान्तिप्राप्त्यर्थं शान्त्यर्थम् असतः सद्गमनम् इति तदपि द कांटेक्स्ट शुड आल्सो बी रिमेम्बर्ड एतद् आउट ऑफ कांटेक्स्ट नास्ति स्वयं कर्म कुर्वन्तः स्वानुभवेन यद्यत् कुर्मः कदाचित् तत्र तृप्तिरेव न भवति शान्तिरेव न भवति परिपूर्णता न भवति तर्हि शास्त्रीय शास्त्रे उक्तम् अहम् अनुसरामि निश्शङ्कं स्वस्थ मनसा शुद्ध मनसा अहं पालनं करोमि मनसः शान्तिः लभ्यते सो बिकॉज आई हैव अ सोर्स ततः मया इदं ज्ञानं प्राप्तं तदहम् अनुसरामि तेन मनः स्वस्थं मदीय अनुभवेन मदीय लिमिटेड नॉलेज यदस्ति तदाधारेण कार्यं कुर्मः तेन कदाचित् दोषाः सम्भवन्ति विशिष्य कामक्रोधादि नियन्त्रणार्थं यद्यदुक्तं तत्सर्वं शास्त्रद्वारा प्राप्तव्यम् तदा मनः शान्तं भवति एवम् असतो मा सद्गमय अत्रापि दिशा दर्शनमेव कृतं परन्तु पूर्णं विवरणं तु न कृतम् एवं चिन्तयितुं शक्यते असत् इत्यस्य डेफिनिशन तु दत्तं सो बेस्ड ऑन दिस डेफिनिशन एतत् सामान्य उदाहरणमपि दातुं शक्नुमः नाम यन्त्रस्य उपयोग नूतनं यन्त्रं क्रीणीमः गृहे सामान्यतः तद् यन्त्रस्य स्वरूपं नट्स् एंड बोल्ट्स् तत्र स्विचेस् एंड बटन्स् सर्वं दृष्ट्वा स्वयं किञ्चित् ऑपरेट कर्तुं प्रयत्नं कुर्मः पूर्वतन यन्त्राणि यानि दृष्टानि फॉर एग्जांपल वाशिंग मशीन इत्येव चिन्तयन्तु सो वी हैव सम वर्किंग नॉलेज अनुभवः विज्ञानम् अस्ति वाशिंग मशीन नाम कीदृशं भवति इत्यादि अतः we start with that experience we start working with this new machine that we have bought परंतु किं भवति वयं if there are advancements additional features in that we will not be able to unlock those until we go to the manual तत्र न अहं जानामि अहं वाशिंग मशीन विषये सर्वं जानामि इति भावनया यदा प्रवर्तामहे तदा कष्टम् either we should have a demonstration by the company representative along with that manual api avashyakam demonstration by the company representative plus the manual अते तदेव शास्त्रीय कर्म विज्ञानं सह यत् डेमोन्स्ट्रेशन ददाति कर्म मैनुअल मध्ये अस्ति अतः मैनुअल बेस्ड knowledge and also the demonstration that is given by the company representative उदाहरणमिदम् एवमेव अस्माकं जीवन विषये एतादृश मैनुअल अस्ति इति तत् शास्त्रं तदेव तत् शास्त्रं जीवन how to operate this machine so तदेव तदर्थमेव शास्त्रं मैनुअल आचार्याः ये जीवन्ति अस्माकं नेत्रयोः पुरतः तेषां सकाशाद्य ज्ञानं तद् विज्ञानम् अथवा भागवत रामायण महाभारतादिषु यत् यानि वचनानि अनुभवात्मकानि वचनानि सन्ति तदपि विज्ञानं भवति वेदस्य विधेः विवरणं
पुराणादिषु महाभारतादिषु यदस्ति तद्विज्ञानं तदेव खलु पौराणिकाः हरिकथाकाराः प्रवचनकाराः ततः खलु वदन्ति। वेदस्य विषये साक्षात् प्रवचनं नास्ति, भागवतसप्ताहः एव अस्ति, रामायणनवाहः एव अस्ति, वेदसप्ताहः इत्येतत् न अत्यन्तं प्रसिद्धः, तस्मात् विज्ञानं ततः लभ्यते। एवं see we are lucky to be born in such a tradition which has all these systems, vyavasthaah santi, parantu vyavasthaah palaniyaah, तदर्थं मन्त्राः स्मारकाः भवन्ति भवत्। एवं असतो मा सद्गमय इति प्रार्थना। कस्य समीपे प्रार्थना? अस्माकं हृदये कश्चन ईश्वरः अस्ति, तस्य समीपे प्रार्थना। नाम बहुधा वयं एषा प्रार्थना किमर्था इति एकः प्रश्नः। बहुधा किं भवति, अस्माकं मनसि इच्छा भवति, न न अहं यत् करोमि तद् असत्, मया सन्मार्गः अनुसरणीयः इति इच्छा भवति। परन्तु परन्तु वयम् इच्छा एकस्मिन् कोणे भवति, हृदये, परन्तु कार्यं तु वयं स्वाभाविककर्मविज्ञानमेव कुर्वन्तः भवामः। What will help us move to transition? A strong will. Now, Maya, I have to change the way I look at the world, the way I live. Parivartaniyam iti strong will avashyakam. येषां तादृशं strong will भवति ते परिवर्तनं प्राप्नुवन्ति, परन्तु येषां तावत् तद् will strong न भवति, तैः किं कर्तुं शक्यते? The weak willed people, what should they do? तेषामपि इच्छा भवति, परन्तु परिवर्तयितुं that inertia, being gotten used to the old ways, परिवर्तने इच्छा तत्र the push न भवति। किं करणीयं? तर्हि प्रार्थनीयम् इति तदपि उक्तं शास्त्रे उल्लिखितमस्ति। यो यम् अर्थं प्रार्थयते, प्रार्थना आवश्यकी। प्रार्थनां वा दृढां कुर्मः, न सन्मार्गे गन्तव्यम् इति प्रार्थना वा यदि दृढीयसी भवति, क्रमेण परिवर्तनम् आयाति। कदाचित् इच्छा इत्यपेक्षया प्रतिदिनस्य इच्छा सा इति प्रार्थना रूपेण यदि तत् क्रियते, तर्हि it helps in building us the strength of the will to transition from what we want to move out from. अतः प्रार्थना strengthens the will. प्रतिदिनम् अहं भगवन्तं साक्षिणं कृत्वा असतो मा सद्गमय इति अहं प्रार्थये चेत् क्रमेण यत् विल् भवति, या धृतिः इत्युच्यते, तदेव विल् पवर्, या धृतिः उच्यते सा धृतिः दृढा भवति। धृतिः यदा दृढा तदा वयं परिवर्तनं लब्धुं शक्नुमः। अतः इयं प्रार्थना बहूनां 99% जनानां तत् परिवर्तयितुम् अथवा जीवनम् असन्मार्गात् सन्मार्गं प्रति गमयितुम् इच्छा तु भवत्येव। कोऽपि no one wants to stay in a state of suffering. Everyone wants to change for the good, but the change will not come about because of the weakness of the will. Dhritihi nyuna. बहु रिसॉल्व कुर्मः खलु, नाना संकल्पान् स्वीकुर्मः, संकल्पः सिद्धिं प्रति न गच्छति, यतोहि तत्र धृतिः न्यूना। धृतिं दृढयितुमेव असतो मा सद्गमय इति। नाम असत् शब्दस्य सत् शब्दस्य च अर्थं दृष्टवन्तः। तद् गमय इति, why are we outsourcing it to someone? Why are we asking it from someone? नाम ईश्वरः आवश्यकः, एकः साक्षी आवश्यकः। He will not say anything but silent he will be watching. Yesterday also you said the same prayer, today also you are saying the same prayer, tomorrow also you will be saying the same prayer. How long will you be praying? When will you make the change? Iti saha
मौन साक्षी रूपेण यदा पश्यति तादृश मौन साक्षी पर्याप्तः। बहूनां मनुष्याणां मनः अस्ति, वयमेव सर्वं कर्तुं शक्नुमः, वदामः चेत् कदाचित् न कुर्मः। केनापि न वक्तव्यं, परन्तु साक्षीभूततया द्रष्टव्यम्। ओ सः पश्यन् अस्ति, अहं तु यत् केवलं मम मनसि प्रार्थना अस्ति, अहं किमपि न कृतवान् इति तादृश भावना प्रतिदिनं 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 प्रार्थना समये यदा वर्धमाना भवति, तदा किं भवति, परिवर्तनार्थं सा धृतिः दृढा भवति। सी, दिस इज द पर्पस ऑफ प्रेयर, दिस इज द मेकानिज्म ऑफ प्रेयर, दिस इज हाउ प्रेयर वर्क्स। अन्यथा कश्चन भगवान् आगत्य मम बुद्धिं परिवर्तयति इति वयम् उपविशामः चेत् ततः कार्यं न चलति। तादृश भावना तः अस्माभिः उद्धृत्य, मनः उद्धृत्य बहिरागन्तव्यम्। कोऽपि अन्यः किमपि न करोति, नो मिरेकल, नो मैजिक इज गोइंग टू हैपन, वी आर द वन्स हू हैव टू मेक द मैजिकल ट्रांसिशन। तदर्थं ईश्वर प्रार्थना अपि एकः उपायः। सः मौन साक्षी रूपेण पश्यति, भवान् कियत् परिवर्तनं प्राप्नोति इति। ततः वयं तं साक्षिणं, वी हैव टू यूज द साक्षी टू अवर बेस्ट थ्रू द प्रेयर। अनन्तरं वी हैव टू मॉडिफाई अवरसेल्फ। यथा एकलव्यः द्रोणाचार्यं साक्षित्वेन कृत्वा स्वयं सामर्थ्यं वर्धितवान्, एवम् अस्माभिः ईश्वरं साक्षिणं कृत्वा असतः सद्गमन अर्थम् अस्माकं धृतिः, विल पवर दृढीकरणीया। तदर्थं प्रार्थना। असतो मा सद् गमय इति प्रार्थना तदर्था इति। So rather than outsourcing things through prayer, it is rather the prayers are a reflection on our own state. पूर्वं कथम् आस्म, इदानीं कथं स्मः इति। अतएव शास्त्रे अपि उच्यते, नदेवा दण्डम, पूर्वमपि प्रारम्भिक कक्षासु अपि अहम् उक्तवान्, नदेवा दण्डमादाय रक्षन्ति पशुपालवत्, यं हि रक्षितुम् इच्छन्ति बुद्ध्या संयोजयन्ति तम्। तर्हि देवाः दण्डं गृहीत्वा बॉडीगार्ड रूपेण रक्षणार्थं न आगच्छन्ति, साक्षी रूपेण स्थित्वा स्वस्य बुद्धेः प्रतिबिम्बं प्रदर्श्य, दिस इज द मिरर टू युवर बिहेवियर, दिस इज द मिरर टू युवर लाइफ। अत्र पश्यतु, भवान् पूर्वं कथम् आसीत्, इदानीं कथम् अस्ति, किञ्चित् चिन्तयतु इति। दे विल जस्ट शो द मिरर टू अस एंड देन सद्बुद्धिं योजयन्ति, तादृश बुद्धिं योजयन्ति इति स्वयं शास्त्रमेव वक्ति। अतः तदर्थं प्रार्थना। असतो मा सद् गमय इति भगवतः समीपे तदर्थं प्रार्थना। अनया शैल्या एव योगसूत्रेषु अपि तीव्र संवेगानाम् आसन्नः ईश्वर प्रणिधानाद्वा इत्युक्तम्। असत् प्रति सद्गमनार्थं, हाँ ओ भवान् मां बोधितवान्, ओ असन्मार्गात् सन्मार्गं प्रति गन्तव्यम् इति भवान् बोधितवान्, अहम् अवगतवान्, तर्हि अहमेव मम बुद्धिम् उपयुज्य, मम धृतिम् उपयुज्य अहमेव तत् परिवर्तनम् आनयामि इति चेत् तीव्र प्रयत्नेन स्वयम् आनेतुं शक्यते। येषां तत् तीव्र प्रयत्ने नैरन्तर्यं न भवितुमर्हति, तेषाम् ईश्वर प्रणिधानं भगवतः प्रार्थना। अतः वेदः प्रार्थना रूपेण यद् वदति, एतत् सामान्य जनानां सर्वेषां येषां that strong will न भवति, तत् will strong कर्तुं, धृतिं दृढां कर्तुं प्रार्थना वर्तते इति तस्य तात्पर्यम्। एवमेव तमसो मा ज्योतिर्गमय। तमः नाम किं? डार्कनेस, अंधकारः इति वा भाष्ये किं वचनं? तमः सर्वं हि अज्ञानम् आवरणात्मकत्वात्। तमः सर्वं, all, indeed, अज्ञानम्, ignorance, wrong knowledge, avaranatmakatvat, it covers, because it covers, because it veils the truth. तमः, अतः अज्ञानं, सर्वविधम् अज्ञानम् अपि तमः इत्युच्यते।
यत् यत् शुद्धं यत् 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 परिपूर्णं तत् अस्माकं नेत्रात् छादयति। तस्मात् यद्यत् तादृशम् अज्ञानम् अस्ति तत्सर्वं तमः इत्युच्यते। विशिष्य अस्माकम् आत्मनः विषये सामान्यतः अस्माकम् अज्ञानम् अविद्या अहं शरीरम् अहं मनः अहम् इन्द्रियाणि इति बोधयन्ति। सामान्य अनुभवः किम् आवृणोति इति चेत् अहं सच्चिदानन्दस्वरूपः शिवानन्द चिदानन्दरूपः शिवोऽहं शिवोऽहम् इति सर्वदा सच्चिदानन्दात्मकं यत् स्वरूपमस्ति तदावृत्य शरीरं भवान् तु मनः भवान् तु इन्द्रियाणि इति यद् बोधयति तादृशं देहात्मबोधः यः तादृशः तत् अज्ञानं तत् तमः इत्युच्यते। ज्योतिः ज्योतिरमृतं पूर्वोक्त विपरीतं ज्योतिः इति शब्दस्य अमृतम् इत्यर्थः। पूर्वोक्त विपरीतं दैवं स्वरूपं प्रकाशात्मकत्वात् ज्ञानं ज्योतिः तदेव अमृतम् अविनाशात्मकत्वात् इति। तर्हि यत् ज्योतिः तत्र अमृतम् इति पदं तद् हैलैट् न करणीयं, तत् भाष्यवाक्यं ज्योतिः इति शब्दस्य अमृतम् इत्यर्थः। तर्हि यत् ज्ञानम् आच्छाद्यते अविद्यया तद् ज्ञानं ज्योतिश्शब्दवाच्यम्। ज्ञानं ज्ञानमेव अज्ञानं तमः ज्ञानं ज्योतिः। तर्हि अज्ञानात्मक तमसः ज्ञानात्मक ज्योतिः। अत्रापि विशिष्य कीदृशम् अज्ञानम् उच्यते? यत् देहेन्द्रिय बुद्धिः तत् अज्ञानं, यत् चैतन्यं मम स्वरूपम् इति तत् ज्ञानम्। अतः तादृश पारमार्थिक ज्ञानं प्रति मां प्रेरय हे भगवन् इति प्रार्थना। अनन्तरं मृत्योर्मा अमृतं गमय इति पदम्। अत्र विशेषेण आचार्याः कथयन्ति न अत्र तृतीये मन्त्रे तिरोहितम् अन्तर्हितमिव अर्थरूपं पूर्वयोरिव मन्त्रयोः अस्ति यथा श्रुतः एव अर्थः इति। नाम अत्र लिखन्ति पूर्वत्र असत् सत् रियल् अनरियल् डार्कनेस लाइट इत्यस्य सामान्य अर्थः भिन्नः, शास्त्रीय अर्थः किंचित् अन्यः। तस्माद् विशेषेण भाष्यं लेखनीयम् आपतितम्। परन्तु मृत्योर्मा अमृतं गमय इत्यत्र यत्किंचित् तिरोहितं नास्ति। इट्स् वेरी ब्लेटेंट ओपन क्लियर। तस्मात् मृत्योर्मा अमृतं गमय इत्यत्र अंतर्हितं तिरोहितं, there is no kind of hidden meaning in that. It's very very clear. We always want to avoid death and want to become immortal. So ataha whatever is the path to immortality tama jnanam पूर्वं यदुक्तं तमसोमा ज्योतिर्गमय इति यदुक्तं, सो तस्यैव पुनरावृत्ति रूपमिदम् इति स्वीकर्तुं शक्यते। यद्यद् मरणधर्म रूपं यद्यद् मर्त्यलोकं प्रति प्रापयति तदपेक्षया यत् ज्ञानं पारमार्थिकं मृत्योः अस्मान् रक्षति, सो तादृशं पारमार्थिकं ज्ञानम् अमृतम् इति तत् स्पष्ट एव अर्थः तत्र इति मन्त्रत्रयं प्रार्थनात्रयम्। सो जीवनस्य परिवर्तनस्य आरम्भः असतः सद्गमय इति। तस्य सारभूत परिवर्तनेन किं जायते? अज्ञानात् ज्ञानं प्रति द मेकानिजम् ऑफ एक्टिविटी। इदानीं see all these three are interconnected also. We can explain the connection also. एतत् त्रयं यदस्ति असतः सद्गमनम् इति चेत् the activity and the wisdom that we have, so tat शास्त्रीयं भवेत्। यदा शास्त्रीयं भवति क्रमेण किं भवति? we move from अज्ञानं to ज्ञानं।
When we move from ajnanam to jnanam, kim bhavati? We move from mortality to immortality. So ajnana jnana praptya kim iti chete. So everything explains the other. असत्तः दुःखम अनुभवामः कुतः आरम्भः दुःखम अनुभवामः जीवने दुःखस्य किं कारणम् असज्जीवनं कुर्वन्तः स्मः नाम स्वाभाविक कर्म विज्ञानवन्तः भवामः तर्हि किं करणीयं सत् शास्त्रीय कर्म विज्ञानं प्रति आगन्तव्यं शास्त्रीय कर्म विज्ञानेन व्हाट इज द चेंज एक्चुअली व्हाट इज द मेकानिज्म ऑफ इट्स वर्किंग अस्माकं अविद्यातः विद्यां प्रति गमनं भवति नाम अज्ञानात् ज्ञानं प्रति गमनं भवति देहात्म बुद्धितः चैतन्यात्मक स्वरूपं यदस्ति अस्माकं स्वाभाविकं तत्प्रति वयं गच्छामः तेन किं भवति इति चेत् शरीरादीनामेव मृत्युः चैतन्यस्य च मृत्युः नास्ति तादृशम् अमरण रूपं अमरण धर्मं तदात्मतत्त्वं वयं प्राप्नुमः तः मृत्योः मा अमृतं गमय इति all the three are very logically systematically organized अतः what we need to do what happens what is the mechanism where do we ultimately reach इति एतत् त्रयमपि एतत् मन्त्रत्रये निहितम् अतः अत्यन्तं नाम अत्यन्तं संक्षिप्तं परन्तु अत्यन्तं सारगर्भितम् अनेनैव अनेन क्रमेण वयं जीवनं परिवर्तयामः चेत् शान्तिः शान्ति समृद्धम् अमृतम् तर्हि अन्यमन्त्रे अपि तत्र अमृतं गमय इति अमृतत्वं किमर्थं प्राप्तव्यं तत्रैव परमा शान्तिः अस्ति शान्ति समृद्धम् अमृतं शान्तिः तत्र समृद्धा पीस् इन् प्लेन्टी तत्र लभ्यते यदा आत्मस्वरूपेण वयं व्यवस्थिताः भवामः तदा तत्र शान्तिः लभ्यते इति षष्ठः अतः अयम् एकः शान्तिमन्त्रः इति अग्रे सप्तमः शान्तिमन्त्रः अस्ति भद्रं कर्णे अत्यन्तं प्रसिद्धः भागद्वये अस्ति मन्त्रस्य आरम्भं केवलं करोमि अस्य चर्चां वयम् अग्रिमकक्षायां कर्तुं शक्नुमः भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः इति सो अयं शान्ति मन्त्रः तैत्तिरीय आरण्यकस्य प्रथम प्रश्नस्य आरम्भे अस्ति तत्र प्रथमः आरण्यकभागः यः अस्ति तत्र आदौ एव शान्तिमन्त्रत्वेनापि अस्ति आदिममन्त्रत्वेनापि भद्रं कर्णेभिः इत्येषः मन्त्रः अस्ति अस्य विवेचनं वयं अग्रिमकक्षायां कुर्मः यदि अद्य असतो मा सद्गमय इति विषये यत् चर्चितं तद्विषये कोऽपि प्रश्नः अस्ति चेत् तत् चर्चां कुर्मः नमस्ते महोदय अत्र तमसो मा ज्योतिर्गमय असतो मा सद्गमय मा इति शब्दः अस्ति मां वा एतद् एव अहम् आवां वयं मां मा आवां इति अस्ति खलु तदा मा इति मामेव एषा वैयक्तिकी प्रार्थना इट्स् अ प्रेयर फॉर एवरी इंडिविजुअल इति अतः मा इति माम् इत्येव सत्यं धन्यवादः महोदय विस्मृतवान् नाम
असतो मा सद्गमय इत्यत्र कं प्रति प्रार्थना क्रियते, ईश्वरं प्रति प्रार्थना क्रियते। का प्रार्थना क्रियते तदपि दृष्टवन्तः। कः करोति एषा एव आत्मविस्मृतिः। वयं विस्मरामः स्वात्मानं। धन्यवादः महोदय। महोदय, अत्र स्वाभाविककर्मविज्ञाने अपि च शास्त्रीयकर्मविज्ञाने तत्र भेदः अस्ति एव, किन्तु तत्र प्रायः दैनन्दिने यानि कर्माणि सन्ति तानि एव प्रायः सन्ति, परन्तु कथं करणीयं तत्र एव भेदः वर्तते वा? स्वाभाविककर्मविज्ञाने इति चेत् स्वभावः, स्वभावशब्दस्यापि किमस्ति, स्वभावशब्दस्यापि बहु विवरणं कृतमस्ति शास्त्रे। नाम सत्वरजस्तम तमः प्रेरिततया यत् कुर्मः तत् स्वाभाविकमिति। इदानीम् उदाहरणं वदामि। जीवने अपि रामस्य समीपं विभीषणः शरणागतिं प्रार्थयमानः आगतः। स्वाभाविकं किं भवति, ओ रावणपक्षात् आगतः अस्ति, तर्हि अयं न योजनीयः, अस्माकं पक्षे सः न योजनीयः इति स्वभावतः शत्रुपक्षात् आगच्छतः जनस्य विषये संशयः भवति। परन्तु रामः किं प्रदर्शितवान्? अभयं, सः मम हितं करोतु अहितं करोतु चिन्ता नास्ति, अभयं सर्वभूतेभ्यो ददाम्येतद् व्रतं मम इति सः स्वस्य दिशादर्शकं यत् प्रेरकं यदस्ति चिन्तनं, यत् शास्त्रीयं चिन्तनं, ये शरणागताः तेषां रक्षणं मया कर्तव्यमेव। स्वभावतः नाम सुग्रीवः अन्ये सर्वेपि मास्तु मास्तु तस्य स्वीकरणं मास्तु इति वदन्ति, परन्तु रामः नाम स्वपूर्वजात् यद् गृहीतं यद् ज्ञानं यदस्ति तदुपयुज्य न अहं शरणागतिं दास्याम्येव इति सः सङ्कल्पं कृतवान्। एतत् शास्त्रीयं कर्मविज्ञानं। स्वाभाविकं कर्मविज्ञानं संशयं करोति, शास्त्रीयं कर्मविज्ञानं तत्र नाम यत्र संशीतिस्थलं तत्र समाधानं प्रयच्छति इति एवम् एकम् उदाहरणम् एवं चिन्तयितुं शक्नुमः। पश्यन्तु, स्वाभाविककर्म अन्य सामान्य उदाहरणमपि ददामि। प्रातः उत्थातव्यं। कदा उत्थातव्यं? यदा उत्थानं भवति तदा उत्थातव्यं। कदाचित् 6 वादनं, कदाचित् 7 वादनं, कदाचित् 8 वादनम् इति स्वाभाविकं। पूर्वतनदिनस्य कार्यानुसारं प्रातःकाले यदा कदापि उत्थानम् इति भवति, तत् स्वाभाविकं। परन्तु शास्त्रं किं वदति? तत्र ब्राह्मे मुहूर्ते उत्तिष्ठेत्। सो 90 minutes बिफोर द सूर्योदय भारते वदामि। सो तदानीम् उत्थातव्यं। तस्मिन् काले कष्टं भवति किञ्चित्, परन्तु यदा अभ्यस्तं भवति तदा तादृशः अत्यन्तं सात्विकः कालः मया लब्धः, तत्र समीचीनं चिन्तनं समीचीनं कार्यम् अस्माभिः कर्तुं शक्यते इति। तत् शास्त्रीयं। शास्त्रात् अन्यतः तस्य ज्ञानं न लभ्यते। तस्मात् एवं जीवने स्वभावतः वयम् उत्तिष्ठामः एव, बुभुक्षा भवत्येव, उत्तिष्ठामः एव, परन्तु कदा उत्थातव्यं, कथं कर्तव्यम् इत्यादि सर्वं शास्त्रात् यदि वयं प्राप्नुमः तर्हि जीवने सुखं लभ्यते, अन्यथा दुःखम्। तर्हि महोदय, स्वभावजन्यः कर्मः, इन्द्रियजन्यः कर्मः, इन्द्रियाणजन्यः कर्मः इति वक्तुं शक्नुमः वा? अनन्तरं माया कारणम् इति वक्तुमपि शक्नुमः। अतः एव नैति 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 इति उक्त्वा शास्त्रीयकर्मम् अनुसरणं कर्तुं शक्नुमः, तथा अस्ति वा? स्वभावः नाम किं महोदय?
यत् मम मनः वदति तदेव अहं करोमि अथवा वाट् एवर् मै सर्कम्स्टेन्सेस् डिक्टेट् and then whatever decision that I do based on my judgment तत् स्वाभाविकम् इति तदेव अहं तत्त्वविषयेपि न वदामि सामान्यजीवने whatever my circumstances dictate and whatever मम अनुभवेन अहं यत् करोमि तत् स्वाभाविकम् मम जीवन परिस्थितेः आधारेण यत् करोमि शास्त्रं तावत् वदति एवं एता न स्वभावतः धनं सम्पादयामि धनं कियत् पर्यन्तं सम्पादयामि अधिकम् आगच्छति चेत् बहुकालं 60 70 80 पर्यन्तं सम्पादयितुम् इच्छा भवत्येव परन्तु शास्त्रं वदति एतावत् पर्यन्तं गृहस्थकालः एतावत् पर्यन्तं वानप्रस्थकालः एतदनन्तरं सन्यासकालः इत्येवम् अस्ति स्थगयतु तत्र अलम् इति स्वयं शास्त्रं वदति तस्मात् तत् वयं तदर्थं शास्त्रं नाम इट इज नॉट अ रिजेक्शन ऑफ स्वाभाविक कर्म विज्ञानं करोतु परन्तु यत्र क्लेशः भवति तर्हि व्हाट वेंट रॉन्ग हाउ वै वेंट रॉन्ग इति यदि ज्ञातव्यं तर्हि शास्त्रीयं कर्म प्रति आगच्छतु तत्र विवरणं सर्वम् अस्ति क्रमेण अवगच्छतु अनन्तरं let there be it is not that swabhavika karma vijnanam whatever I do is to be completely shed no इदानीं मम अनुभवेन मम ज्ञानेन यत् करोमि तत् करोम्येव किञ्चित् किञ्चित् टु फैंड सॉल्यूशंस शास्त्रं प्रति आगच्छतु अनन्तरं पूर्णतया शास्त्रीय मार्गं क्रमेण स्वीकर्तुम् अर्हति केवलम् आत्मज्ञानविषये इति न वदामि अतएव अहं दन्तधावनं प्रातरुत्थानम् इति सामान्य उदाहरणानि एव वदामि ततः आरभ्य शास्त्रात् वयं पठितुं शक्नुमः इति मन्दं मन्दं गमनीयम् मन्दं मन्दं ट्रान्सिशन् कर्तुं शक्यते स्वभावतः वयं कथम् उपविशामः आसने उपविशामः कथञ्चित् आसने उपविशामः योगशास्त्रं वदति स्थिरसुखम् आसनं भवतः मेरुदण्डः ऋजुः भवतु किञ्चित् तत्र अभ्यासं करोतु इति वदति स्वभावतः वयम् उपविशामः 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 बैक पेन आगच्छति नी पेन आगच्छति सर्वम् आगच्छति किञ्चित् शास्त्रीय मार्गं प्रति आगच्छतु किञ्चित् योगासनाभ्यासं करोतु स्वभावतः यत् प्राप्तवान् ततः भवान् परिष्कारं प्राप्नोति स्वभावतः वयं श्वासोच्छ्वासं कुर्मः प्राणायामं करोतु शास्त्रोक्तविधानेन तदा स्वाभाविक कार्यात् यः क्लेशः सम्पादितः तस्य परिष्कारः इदं भवति स्वभावतः मनः किमपि किमपि चिन्तयति किञ्चित् ध्यानवर्गम् आगच्छतु किञ्चित् मनः एकाग्रं कर्तुं प्रयत्नं करोतु तत् शास्त्रीयं कर्म अतः स्वाभाविकमेव अस्माभिः करणीयं तदेव दट् इस् वाट् वी हैव टू ट्रावेल परन्तु मध्ये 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 किञ्चित् शास्त्रस्पर्शः भवतु तेन परिवर्तनम् आयाति यदा किञ्चित् किञ्चित् परिवर्तनेन सन्तुष्टाः भवामः पूर्णपरिवर्तनार्थनम् अनन्तरं सिद्धाः भवामः सर्वं त्यक्त्वा इदानीमेव आगच्छतु इति न क्रमेण we will use it and then we will get the move तद् विषये प्रार्थना अपि आवश्यकी भवति भवता सम्यक् उक्तं प्रार्थनायाः विशिष्टतायाः विषये अपि किमर्थं चेत् अस्मिन् जगति सर्वे प्रतिदिनं सर्वे बहवः जनाः एतं मन्त्रं असतो मा सद्गमय प्रार्थनां करोति किन्तु सर्वे रटनं कृत्वा शुकवत् वदति अर्थस्य चिन्तनं न कुर्वन्ति किमर्थं चेत् वयं स्थानपरिवर्तनं स्थितिपरिवर्तनं कम्प्लेसेंट भवामः इनर्शिया भवति अन्य स्थितिं गन्तुम् इच्छा अस्ति चेदपि स्टक् भवामः अतः प्रतिदिनं प्रार्थनां कृत्वा साक्षिरूपेण भवति सहायं भवति इति बहु सम्यक्तया उक्तं तत्तु धन्यवादः अन्यः कोऽपि प्रश्नः नास्ति चेत् अत्र स्थगयामः
ॐ कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः धन्यवादः महोदय। धन्यवादः।